श्रीवाराह्यै नमः वो श्रीवाराह्यै नमः कृष्णवर्णान्तुवारा महिषस्थां महोदरीं वरदां दण्डिनीं खड्गं बिभ्रतीं दक्षिणे करे खेटपात्रा वामे सुकरास्यां भजाम्यहं नमोऽस्तु देवि वाराहि जयैकारस्वरूपिणी जपित्वा भूमिरूपेण नमो भगवतः प्रिये जयक्रोडास्तु वाराहि देवित्वाञ्च जय जयवाराहि विश्वेसि मुख्यवाराहि ते नमः मुख्यवाराहि वन्दे त्वा अन्धे अन्धिनि ते नमः सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः नमस्तम्भिनिस्तम्भे त्वा जृम्भे जृम्भिणि ते नमः रुन्धे रुन्धिनि वन्दे त्वा नमो देवी तु मोहिनी स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः बाहोस्तम्भकरी वन्दे चित्तस्तम्भिते नमः चक्षुस्तम्भिनि त्वां मुख्य स्तम्भिनीते नमो नमः जगत्स्तम्भिनि वन्दे त्वा जिह्वास्तम्भनकारिणि स्तम्भनं कुरु शत्रूणा कुरु मे शत्रुनाशनं शीघ्रं वस्यञ्च कुरुते योग्ने वाचात्मिके नमः ठचतुष्टयरूपे त्वा शरणम् सर्वदा भजे हुमात्मिके फट्रूपेण, जय आद्यानने शिवे देहि मे सकलान् कामान् वाराहि जगदीश्वरी नमस्तुभ्यं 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 नमो नमः किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानुवदर्चितायां किं दुष्करं त्वयि सकृत्स्मृतिमागताय किं दुर्जयं त्वयि कृतस्तुतिवादपुंसा ओ श्री नमः वो श्रीवाराह्यै नमः वो श्री वाराह्यै नमः